रामो रामो राम रामो रामो राम इति प्रजानामभवन् कथाः इति प्रजानामभवन् कथाः रामभूतं जगदभूः रामभूतं जगदभूः रामे राज्यं प्रशासति रामे राज्यं प्रशासति रामो रामो राम इति प्रजानामभवन् कथाः रामो रामो राम इति प्रजानामभवन् कथाः रामभूतं जगदभूद्रामे राज्यं प्रशासति रामभूतं जगदभूद्रामे राज्यं प्रशासति रामो रामो राम इति प्रजानामभवन् कथाः रामभूतं जगदभूद्रामे राज्यं प्रशासति नित्यपुष्पा नित्यफला नित्यपुष्पा नित्यफला स्तरवः स्कन्धविसृताः स्तरवः स्कन्धविसृताः काले वर्षी च पर्जन्यः काले वर्षी च पर्जन्यः सुखस्पर्शश्च मारुतः सुखस्पर्शश्च मारुतः नित्यपुष्पा नित्यफला स्तरवः स्कन्धविसृताः नित्यपुष्पा नित्यफला स्तरवः स्कन्धविसृताः काले वर्षी च पर्जन्यः सुखस्पर्शश्च मारुतः काले वर्षी च पर्जन्यः सुखस्पर्शश्च मारुतः नित्यपुष्पा नित्यफला स्तरवः स्कन्धविसृताः काले वर्षी च पर्जन्यः सुखस्पर्शश्च मारुतः ब्राह्मणाः क्षत्रिया वैश्याः ब्राह्मणाः क्षत्रिया वैश्याः शूद्रो लोभविवर्जिताः शूद्रो लोभविवर्जिताः स्वकर्मसु प्रवर्तन्ते स्वकर्मसु प्रवर्तन्ते तुष्टाः स्वैरेव कर्मभिः तुष्टाः स्वैरेव कर्मभिः ब्राह्मणाः क्षत्रिया वैश्याः शूद्रो लोभविवर्जिताः ब्राह्मणाः क्षत्रिया वैश्याः शूद्रो लोभविवर्जिताः स्वकर्मसु प्रवर्तन्ते तुष्टाः स्वैरेव कर्मभिः स्वकर्मसु प्रवर्तन्ते तुष्टाः स्वैरेव कर्मभिः ब्राह्मणाः क्षत्रिया वैश्याः शूद्रो लोभविवर्जिताः स्वकर्मसु प्रवर्तन्ते तुष्टाः स्वैरेव कर्मभिः आसन् प्रजाधर्मरता रामे शासतिनानृताः रामे शासतिनानृताः सर्वे लक्षणसम्पन्नाः सर्वे धर्मपरायणाः आसन् प्रजाधर्मरता रामे शासतिनानृताः आसन् प्रजाधर्मरता रामे शासतिनानृताः सर्वे लक्षणसम्पन्नाः सर्वे धर्मपरायणाः सर्वे धर्मपरायणाः आसन् प्रजाधर्मरता रामे शासतिनानृताः सर्वे लक्षणसम्पन्नाः सर्वे धर्मपरायणाः दशवर्षसहस्राणि दशवर्षशतानि च भ्रातृभिः सहितः श्रीमान् रामो राज्यमकारयत् दशवर्षसहस्राणि दशवर्षशतानि च भ्रातृभिः सहितः श्रीमान् रामो राज्यमकारयत् दशवर्षसहस्राणि दशवर्षशतानि च भ्रातृभिः सहितः श्रीमान् रामो राज्यमकारयत्। जय श्री राम।